प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुष्कमार्गसिद्धये वातब्रह्मवादककुण्डं प्रथमं वक्रतुण्डं ध्वंसयेकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्धिं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपे गणपतिस्तोत्रं षड्भिर्मासैफलं लभे संवत्सरे सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यः लिखित्वा समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता इति श्रीनारदपुराणे संकष्टनाशनं नाम गणेशस्तोत्रम् तस्य